तपस्वाध्यायनिरतं तपस्विं वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। कोऽन्वास्मिन् सम्प्रथं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण चको युक्तः सर्वभूतेषु कोहितः विद्वान् कः समर्थं च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् कस्य अनसूयकः कस्य बिभ्यति देवाश्च जयतरुषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परमं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं स्नरं श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये तत्त्वया कीर्तितगुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। इक्ष्वाकुंस प्रभवो रामो नाम धनुस्तः नियतात्मा महावीर्यो धृतिमान् वशी बुद्धिमान् नीतिमान् वाङ्मी श्रीमान् शत्रुनिबर्हणः विपुलांशो महाबाहुः कम्बुग्रीवमहाहनुः महोरस्को महिश्वासो गूढजात्रो अरिन्दमः आजानुबाहुः सुशिराः सुललाटसुविक्रमः समसमविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्य समाधिमान् प्रजापतिः समः श्रीमान् दादरिपुनिसूदनः रक्षिता जीवलोकस्य स्वधर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवीसमः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यवराज्येन संयोक्तुम् इच्छत् पित्यामहीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्यादकैकेयी पूर्वं दत्तवरा देवी परमेनम् अयाचत निवासनं च रामस्य भरतस्याभिषेचनम् स सत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीरः प्रतिज्ञाम् अनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजुगामः स्नेहाद्वियसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयतो भ्रातुः सौभ्रातृमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं प्रिया दशरथेन च शृङ्गिबेरपुरे सूतं गङ्गाकुले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया देवनेन वनं गत्वा नदीस्थित्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमानसधं कृत्वा रमामनावने त्रयः देवगन्धर्वसङ्काशाः तत्र ते न्यवसन् सुखं चित्रकूटं गते रामपुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरलो वसिष्ठं प्रमुखैर्द्विजै नियुज्यमानो राज्याय नच्छैद्राज्यं महाबलः स जगाम वनं वीरो रामपादप्रसादकः गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् आयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् रामोऽपि परमोधारः सुमहायशः
न चैच्छत्पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः सकामम् अनवाप्यैव रामपाद पुनःस्पृशन् नन्दिग्रामे करोत् राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनर्लक्ष्य नागरस्य जनस्य च तत्र गमनमेकाग्रो दण्डकान् प्रविश्य तु महारण्यं रामो राजीवलोचनः विरादं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्रहैन्द्रं शरासनं खड्गं च परमप्रीतः तूनी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयो भाग्यमन् सर्वे वधयासुररक्षसां न तेषां प्रतिशुश्राव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यादुक्त्यान् सर्वराक्षसान् खरं त्रिशिरं चैव दूषणं चैव रक्षसाम् निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवासता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14। ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः साहाय्यं परयामास मारीचं नाम राक्षसं वार्यमाणः मारीचेन स रावणः न विराधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजा जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहितं दृष्ट्वा हृतं श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्दर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहु ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीं धर्मचारिणीं शमणीं धर्मनिपुणाम् अभिगच्छेति राघव सोऽभ्यगच्छन् महातेजः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यग्रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचना चैव सुग्रीवेन समागतः सुग्रीवाय च तत्सरं शंसद्रामो महाबलः अदितस्तद्यदा वृत्तं सीतयाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकारसख्यं रामेण प्रीतश्चैवाग्निसाक्षिकं ततो वानरराजेन वैरानुकदनं प्रति रामया वेदितं सर्वं प्रणयाद्दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवस्यङ्कितश्चासि नित्यं वीर्येण प्रत्ययार्थं तु दुन्दुभे कायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्यच्छास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं बिभेद च पुनस्तालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं ततः प्रीतमनास्तेन विश्वस्तः सः महाकपिः किष्किन्धां
रामसहितो जगाम च गुहं तदा ततो गर्जत् हरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महिता निर्जगाम हरीश्वरः अनुमान्य तदा तारां सुग्रीवेन समागतः निजगान च तत्रैनं शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जन्मकात्मजम् ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली शतयोजनविस्तीर्णं पुप्लवे लवणार्णवम् तत्र लङ्कां समापाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गतम् निवेदयित्वा विज्ञापं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मूर्धयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि सुरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मत्तमात्मानं ज्ञात्वा पैतामहद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रनिस्तान् यादृच्छया तथा दग्ध्वा पुरीं लङ्कां ऋते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयदमेयात्मा दृष्ट्वा सीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पतिः समुद्रवचनाच्चैव नलं सेतुमकरायत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् तमुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा स सीता विवेशज्वलनं सती ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्पृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यां सुचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृतस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन महाद्रुतः भरद्वाजाश्रयं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां कल्पन् सुग्रीवसहितश्च सः पुष्पकं तत् समारुह्य नन्दिग्रामं ययौ तथा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नगः रामः सीतमनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टो मुदितो लोकः तुष्टसुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः सपुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सुमज्जन्ति जन्तवः न वातजं भयं किञ्चित् नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदितः सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तदा बहुसुवर्णकैः गवां कोट्ययुतं दत्त्वा विद्वद्यो
विधिपूर्वकम् असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः रघुवंशान् शतगुणान् स्थापयिष्यति राघवः। चतुर्वर्णं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति। दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति। इदं पवित्रं पापज्ञं पुण्यं वेदैश्च निर्मितं। यः पठेद्रामचरितं सर्वपापैः प्रमुच्यते। एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते। पठन् द्विजो वाग्वृषभत्वमीयात् स्यात्क्षत्रियो भूमिपतित्वमीयात्। वणिज्गणः पुण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे प्रथमः सर्गः। संक्षेप रामायण 100 श्लोकाः।